ॐ श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुश्चत्वारिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः धिच इति। सूत्रस्य अर्थः दृष्टः धातु प्रत्यये परे सलोपः स्यात् इति। ततश्च तत्र एधिताद्ध्वे इति रूपं साधितं। नाम एधितास्ध्वे इत्यवस्थायां सकारस्य लोपः तदनन्तरम् एधिताद्ध्वे इति रूपं लब्धम्। ततः ह एति इति सूत्रम् अग्रे पठितम्। तत्र तासस्त्योः सस्य हः स्यात् एति परे इति अर्थः दृष्टः। एधिताहे एधितास हे एधितास ए इत्यवस्थायां सकारस्य लोपे सति एधिताहे इति रूपं साधितं। ततः एधितास्वहे एधितास्महे इति रूपद्वयम् इतोपि साधितम्। एवञ्च लुट्लकारस्य इमानि क्रियापदानि साधितानि। तदनन्तरं लृट्लकारे एधिष्यते एधिष्येते एधिष्यन्ते एधिष्यसे एधिष्येथे एधिष्यध्वे एधिष्ये एधिष्यावहे एधिष्यामहे इति इमानि उदाहरणानि अपि अस्माभिः साधितानि। एतेषाम् उदाहरणानां प्रक्रियाक्रमः सूत्रपूर्वकं व्याख्यात्रा तत्र स्वयमेव उक्तं, यच्च अस्माभिः पठितं, व्याख्यामाश्रित्यापि पठितम् इति भावः। ततः लोटः रूपाणि अपि दृष्टानि। तत्र द्वित्राणि सूत्राणि मुख्यतया अस्माभिः दृष्टानि। आमेतः इति एकं सूत्रं, तस्य अर्थः दृष्टः लोटः एकारस्य आं स्यात् इति। ततः एधताम् एधेताम् एधन्ताम् इति रूपत्रयम् अस्माभिः साधितम्। एवञ्च सवाभ्यां वामौ इति अग्रे सूत्रं पठितम्। सूत्रस्य अर्थः तत्र दृष्टः सकारवकाराभ्यां परस्य लोडेतः क्रमात् वा एतौ स्तः इति। ततः एधस्व एधेथाम् एधध्वम् इति रूपाणि साधितानि मध्यमपुरुषे। उत्तमपुरुषे तत्र विशेषः पठितः एत ऐ इति सूत्रम्। तत्र लोडुत्तमस्य एत ऐ स्यात् इति सूत्रस्य अर्थः दृष्टः। तत्र उक्तम् आमोपवादः, नाम आम् इत्यस्य अपवादः अयं भवति। ततः एधै एधावहै एधावहै इति इमानि रूपाणि तत्र साधितानि। ततश्च
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। एधावहै एधामहै इति वहिमह्योः टेः एत्वे शपि एकारस्य ऐत्वे आटि सवर्णदीर्घः इति लोट प्रक्रिया। अथ एधधातोर्लङि लुङ्लङ् षवुदात्तः इत्यडागमे वृद्धिं बाधित्वा परत्वात् अतो गुणे इति पररूपे प्राप्ते इति पररूपप्राप्तिं पुरस्कृत्य व्याख्यायां यद्विवरणं पठितं तदस्माभिः अत्र पठितम्। व्याख्यायां यद्विवरणम् उक्तं तदस्माभिः पठितम्। एतावान् विषयः अस्माभिः तत्र अस्मिन् 44 पाठे पठितः। अधुना अस्माकं क्रमे 45 एषः पाठः भुवादिप्रकरणस्य आरब्धो भवति। तत्र अग्रे अस्माभिः सूत्रं पठनीयं वर्तते। सूत्रं च भवति अग्रिमम् एवम् आडजादीनाम् इति। सूत्रे द्वे पदे स्तः। एकं पदं तु प्रथमम् आट् इति, सम्यक्। द्वितीयं पदं भवति अजादीनाम् इति। तत्र अच् आदौ येषां ते अजादयः, अच् नाम स्वरः, तेषाम् अजादीनाम् एवं रीत्या विग्रहः अत्र कर्तव्यः। अग्रे कथयति लुङादिष्विति। सूत्रार्थः कृतः खलु। अजादीनाम् आट् स्यात् लुङादिषु इति। कुतः लुङादिषु इति अर्थः आयातः? अपि च लुङादयः इति के? व्याख्याता कथयति लुङ् लङ् लृङ्षु इति अनुवृत्तेरिति भावः। नाम इतः प्राक्तनमेव सूत्रं भवति लुङ् लङ् लृङ्ष्वडुदात्तः। तच्च सूत्रं भूधातुनिरूपणावसरे अस्माभिः पठितम् एवं खलु। अतः लुङ् यदा परतः भवति, लृङ् यदा परतः भवति, लङ् च यदा परतः भवति, लुङ् लङ् लृङ् एते त्रयः यदा परतः भवन्ति तत्र अजादेः धातोः नाम अजादिभ्यः यदा एते त्रयः परतः भवन्ति क्रमशः, तदा अजादिः यः धातुः तस्य आट् इति आगमो भवति। कथयति अटोपवाद इति मूले उक्तं खलु। अटोपवादः नाम प्रकृते अडागमः प्राप्तः भवति, तम् अडागमं प्रबाध्य अयम् आट् प्रवर्तते इति भावः। सम्यक्। कथयति अटि सति पररूपं स्यात् इति भावः। नाम अडागमः अत्र यदि स्यात्, क्व एध लङ् एध लङ्, तर्हि पररूपम् एध इत्येव लभ्येत। अकार एकारयोः स्थाने एध इत्येव एकारः एव श्रूयेत। अपेक्षितः कः? ऐ इति अपेक्षितः। अत एव ऐधता इति सिद्ध्यति। सम्यक्। तर्हि किमुच्यते?
आटश्च इत्यनन्तरं वृद्धिरिति शेषः। सम्यक्। नाम प्रकृते आडागमः भवति आ एध लङ् एवं किल। तत्र वदिष्यति प्रक्रियाम् अग्रे। नाम आ ए अनयोः वृद्धिः भवति केन आटश्च। आटश्च इति च सूत्रम् अस्माभिः शब्दाधिकारे पठितमेव। सम्यक्। कथयति यद्यपि वृद्धिरेचि इति एतेधत्यूढसु इति वा वृद्धौ इदं सिद्ध्यति। क्व आ एध इत्यत्र वृद्धिः नाम आ ए अनयोः वृद्धिः वृद्धिरेचि इत्यनेन सूत्रेण अथवा एतेधत्यूढसु इत्यनेन सूत्रेणापि सिद्ध्यति। तथापि ऐक्षत् इत्याद्यर्थं सूत्रम् इहापि न्याय्यत्वात् उपन्यस्तम्। नाम ऐक्षत् इत्यत्र वृद्धिर्न भवति केन वृद्धिरेचि इत्यनेन वा एतेधत्यूढसु इत्यनेन वा। कुतो न भवति यतोहि तत्र एच् परकत्वं न लभ्यते। आ इत्यस्मात् परतः ईक्षधातोः ईकारः लभ्यते। यदि इदं सूत्रं न स्यात् तर्हि गुणः तत्र स्यात् ए इति स्यात्, वृद्धिर्न स्यात्। कुतः? निमित्ताभावात्। एक्षत इति स्यात्, अपेक्षितं तु तत्र ऐक्षत इति। अयञ्च विचारः तत्र आटश्च इति सूत्रनिरूपणावसरे शब्दाधिकारे अस्माभिः श्रुत आसीत्, भवन्तः स्मरेयुः। सम्यक्। अग्रे उच्यते ऐधत इति मूले आटश्च इति उक्त्वा ऐधत इति न आटश्च इति वृद्धिमूले स्मारिता, तदनन्तरं रूपाणि उच्यन्ते। ऐधत इति कथयति लङस्तादेशे नाम एध ता एध लङ् लङः तादेशः एध ता शपि शपिति विकरणप्रत्ययः एध आ ता आडागमे आ एध आ ता आटश्च इति वृद्धिः नाम आ ए अनयोः स्थाने ऐ इति वृद्धिवर्णः भवति। ऐध आ ता ऐधता इति च रूपं तत्र सिद्धं भवति। सम्यक्। ततः लङादेशानां टिदादेशत्वाभावात् एत्वं न भवति। नाम प्रकृते त इत्यस्य टितात्मनेपदानां टेरे इत्यनेन एकारः कुतो न विहितः इति चेत् प्रकृते लङादेशः यः कृतः वर्तते सः नाम त इति आदेशः यः कृतः वर्तते सः टित् नास्ति। कुतः? यतोहि यस्य स्थाने सः विहितः सः एव टित् नास्ति, सः तु ङित् अस्ति। कः सः इति चेत् लङ् इति। लङ् इति प्रत्ययस्य स्थाने खलु त इति आदेशः विहितः। लङ् तु टित् नास्ति, सः टित् नास्ति तर्हि तट्टिद्धर्मः तादेशे अपि कथं वा आनेतुं शक्यः। अतः एत्वं टितात्मनेपदानां टेरे इत्यस्य प्रवृत्तिः ङिल्लकारेषु विस्मर्तव्या एव। अस्तु। कथयति आडजादीनाम् इति सूत्रं भाष्ये प्रत्याख्यातम्। भाष्ये अस्य सूत्रस्य प्रत्याख्यानं कृतं वर्तते। किमर्थम् इदं सूत्रं भाष्ये खण्डितं वर्तते? अयं भाष्यस्थः एव विषयः। सद्यः अत्र प्रत्याख्यानचर्चा व्याख्यात्रा न कृता, अतः वयम् अत्रैव एतावदेव विज्ञाय अग्रे गच्छन्तः स्मः। नाम कां युक्तिं पुरस्कृत्य इदं सूत्रं
प्रत्याख्यातं वर्तते इति भावः। नाम इदं सूत्रं यदि न स्यात् तर्हि कथम् ऐधता इत्यादीनि रूपाणि तत्र सिद्धिं प्राप्नुयुः इति अयं भाष्यस्थः विषयः भाष्ये एव द्रष्टव्यः। अस्तु, अग्रे उच्यते। नाम प्रथमपुरुषस्य द्विवचनस्य क्रियापदम् उच्यते। ऐधेताम् इति कथयति। आतामि शपि, नाम एध आतां, शप एध अ आतां, आटि आ एध अ आतां। सम्यक्। तर्हि तदेव आटश्च इति वृद्धिः। ऐध अ आताम्, ऐध आताम् इति लब्धं खलु। कथयति अग्रे। आटिवृद्धिः, वृद्धिः कृता। अग्रे कथयति आतोङितः इति आकारस्य इय, एवं किल। ऐध इय ताम्, आदुगुणः यलोपः। न ऐध इय इत्यत्र अकार इकारयोः गुणः। ऐधेय ताम्, यलोपः, लोपोयोर्वलित्यनेन यकारस्य लोपः। ऐध ताम् मेलनेन नैव ऐधेताम्, यतोहि गुणः जातः खलु। ऐधत ऐधेताम् इति प्रथमपुरुषस्य द्विवचनस्य रूपं सिद्धं। द्विवचने रूपं सिद्धं। बहुवचने ऐधन्ता इति रूपं मूले प्रदत्तं वर्तते। व्याख्याता कथयति ऐधन्तेति कथयति। झेरन्तादेशः, नाम एध झ, झोन्तः एध अन्ता, शप् एध अ अन्ता, आडागमः आडजादीनाम् इत्यनेन। आ एध अ अन्ता, वृद्धिः ऐध अ अन्ता, अतो गुण इत्यनेन पररूपमपि स्मर्तव्यम्। शपः यः अकारः, अन्तादेशश्च यः, अन्तादेशस्य च यः अकारः, तयोः द्वयोः स्थाने पररूपविधानमपि अत्र द्रष्टव्यम्। अतः ऐधन्ता इति रूपं तत्र सिद्धं भवति। समीचीनम्। इति प्रथमपुरुषस्य रूपाणि। मध्यमपुरुषस्य रूपम् एकवचने मूले प्रदत्तं वर्तते। ऐधथाः, व्याख्याता कथयति तत्र ऐधथा इति कथयति। थास् अर्थात् एध, थास्, शप् एध अ थास्, आट् आ एध अ थास्, वृद्धिः नाम तत्र वृद्धिरे आटश्च इत्यनेन वृद्धिः। ऐध थास्, ऐधथास् सस्यऋत्वे विसर्गे सति ऐधथाः इति रूपं मध्यमपुरुषस्य एकवचने सिद्ध्यति। द्विवचनस्य रूपं मूले प्रदत्तम् ऐधेथाम्, तत्र कथयति व्याख्याता ऐधेथाम् इति कथयति। आथाम् अर्थात् एध आथाम्, शप् एध अ आथाम्, आडागमः आडजादीनाम्, एवं खलु। आ एध आथाम्, वृद्धिः आटश्च इत्यनेन इत्यर्थः। ऐध अ आथाम्, इय नाम आतोङितः इत्यनेन आस्थाने इयादेशः। ऐध अ इय थाम्, आदुगुणः एधेय थाम्, यलोपः यकारस्य लोपः। ऐधे थाम् इति रूपं सिद्धं भवति। नाम ऐधे ताम् इति यथा अस्माभिः साधितं तत्र प्रथमाविभक्तेः द्विवचने तद्वद् आथामि सति अपि समाना एव प्रक्रिया। प्रत्यये भेदः तावदेव, प्रत्ययेपि तकारथकारभेदः। अस्तु,
अग्रे कथयति ऐधध्वं नाम मध्यमपुरुषस्य बहुवचने रूपं ध्वम् एधध्वं शप् एध ध्वम् आट् आ एध ध्वं वृद्धिः ऐध ध्वं मेलनेन ऐधध्वम् इति रूपं सरलतया सिद्ध्यति। सम्यक्। अग्रे कथयति ऐधे इति नाम उत्तमपुरुषस्य एकवचनस्य रूपविषये चर्चां करोति इति भावः। तत्र इट् इड्वहिमहिम् इति उच्यते खलु। इट् इति प्रत्ययः एध इट् इटः इ अवशिष्यते एध इ शप् तत्र एध इ आदगुणः एवं खलु। एधे आटो वृद्धिः नाम आडागमः भवति वृद्धिश्च ऐध ए मेलनेन ऐधे इति रूपं तत्र सिद्धं भवति। समीचीनम्। अग्रे कथयति ऐधावहि ऐधामहि मूले रूपद्वयं दत्तं खलु उत्तमपुरुषस्य। कथयति वहिमह्योः शप् एवं किल। अर्थात् एधवहि एधमहि एध अवहि एध अमहि आट् उभयत्र आडागमः आ एध अवहि आ एध अमहि वृद्धिः आटश्च इत्यनेन ऐध अवहि ऐध अमहि अतो दीर्घो ञञ इत्यनेन दीर्घः ऐधा वहि ऐधामहि इति रूपद्वयं तत्र भवति सिद्धम्। अग्रे कथयति इति लङ् प्रक्रिया नाम लङ् लकारस्य सिद्धिः एवं रीत्या अत्र सम्पन्ना भवति इति भावः। समीचीनम्। अधुना लङः अनन्तरं क्रमः भवति लिङ्लकारस्य। लिङ्लकारे च नाम भेदद्वयं वयं पठामः। विद्यादिलिङ्गे कः आशिषि लिङ् च इति अपरः। आदौ विद्यादौ यः लिङ् विहितः तद्विषये वयं पश्यामः। तत्र व्याख्याता कथयति लिङ्गस्य युट् नाम सूत्रं प्रति इङ्गितं करोति। मूले सूत्रं वर्तते लिङ्गस्य युट् इति इत्यस्ति। तत्र मूले उक्तं सूत्रार्थः उक्तः। सूत्रार्थं पश्यामः। कथयति लिङ्गात्मने पदस्य स्यूडागमः स्यात्। एवं खलु नाम लिङ्गः स्थाने लिङ् इति प्रत्ययस्य स्थाने आत्मनेपदसंज्ञकः लादेशः यः विहितः अस्ति तस्य लादेशस्य सीयुट् इति आगमः भवति। कुतः नाम लिङ्गात्मनेपदस्य इति अर्थः कुतः आयातः इति चेत् इतः पूर्वं यासुट् परस्मैपदेषु दातुम् इच्छा इत्युच्यते खलु। तत्र परस्मैपदस्य उच्यते यासुट्। अतः परस्मैपदस्य विधानं कृतं तर्हि परिशेषत्वात् आत्मनेपदसंज्ञकः एव लभ्यते। अतः आत्मनेपदसंज्ञकः प्रकृते यासुट् परस्मैपदेषु दातुम् इच्छेत्यत्र परस्मैपदानां ग्रहणात् आक्षेपात् लभ्यते। नाम इदानीम् अत्र आत्मनेपदस्य सीयुडागमः भविष्यति।
तत्र अयासुट् इति न व्याख्याता कथयति स्पष्टम्, अर्थात् सूत्रार्थः स्पष्टः एव अस्ति, भवन्तः मूलं दृष्ट्वा एव अवगन्तुं शक्नुवन्ति, क्लेशः नास्ति। अग्रे स्पष्टीकरणं करोति। परस्मैपदानां लिङ्गादेशानां यासुडागमविधानात् आत्मनेपदविषयमिदम् इति। तदेव परस्मैपदानां लिङ्गादेशानां तु यासुड् परस्मैपदेषु दात्वम् इत्यनेन यासुडागमः कृतः। अतः अधुना यः सीयुड् उच्यमानः वर्तते सः आत्मनेपदविषयः वर्तते, एवं खलु। परस्मैपदानामेव यासुडपि भवतु सीयुडपि भवतु इति तु न सम्भवति खलु। अतः प्रकृते अयं विषयः आत्मनेपदसम्बद्धः वर्तते इति अस्माभिः अत्र ज्ञेयम्। सम्यक्। अग्रे कथयति सीयुटि टकार इति। सीयुट् इत्यत्र टकारः इति संज्ञकः अस्ति। उकार उच्चारणार्थः, उकारस्तु उच्चारणाय स्वीकृतः। तर्हि अवशिष्यते किं? सीय इति यकारान्तः अयम् आगमः वर्तते। अयम् आगमः इति तित्करणेन ज्ञायते। सम्यक्। अग्रे कथयति सलोप इति। मूले उक्तं खलु सलोपः। केन सलोपः? लिङ्गस्सलोपोऽनन्त्यस्य इत्यनेन इति शेषः। तच्च सूत्रम् अस्माभिः पूर्वं पठितं। सम्यक्। अस्तु, तर्हि मुख्यान् विषयान् अत्र स्मारितवान्, नाम सलोपं स्मारितवान्। मुख्यञ्च विधानं सीयुडागमम् अत्र कृतवान्, नाम तत्सम्बद्धं सूत्रं पठितवान्। अधुना तत्र रूपं साध्यते। तत्र मूले रूपं प्रदत्तं, नाम क्रियापदं प्रदत्तं वर्तते एधेता इति। तत्र व्याख्याता कथयति एधेतेति कथयति। लिङ्गः तादेशः, नाम एध लिङ्। लिङ् च केन सूत्रेण? विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ्। सम्यक्। तत्र एध लिङ्, तस्य तादेशः एध ता। सम्यक्। ततः सीयुट्, त इत्यस्य सीयुडागमः भवति। एध सीय ता, सीयुटः सीय अवशिष्यते इति जानीमः। शप् अर्थात् कर्तृशप् इत्यनेन शप् इति विकरणप्रत्ययो भवति, एवं खलु। अतः एध आ सीय ता सलोपः, नाम सीय इत्यस्य सकारस्य लोपः भवति। केन? लिङ्गस्सलोपोऽनन्त्यस्य, अनन्त्यः अयं सकारः, अतः लोपः भवति। का स्थितिः? एध आ अर्थात् शप्, एध आ ईय ता कथयति आद्गुणः, नाम शपः यः अकारः, सीयुटः यः ईकारः, अनयोः गुणः। एधेय ता। अग्रे कथयति यलोपः, नाम यकारस्य लोपो भवति। एधेता इति रूपं लिङ्लकारस्य प्रथमपुरुषस्य एकवचने सिद्ध्यति। सम्यक्। द्विवचने तत्र क्रियापदम् उक्तम् एधेयाथाम् इति। समीचीनं। तत्र एधेयाथां नाम तद् प्रत्ययः वर्तते आतां, तदेव व्याख्याता कथयन् अस्ति। आतामि सीयुट्, एध सीय आतां। शप् एध आ सीय आतां सलोपः। एध आ
ईय आताम् एवं खलु लिङ्गस्य लोपोऽनन्त्यस्य इत्यनेन आदुगुणः शपः यः अकारः ईय इत्यस्य च यः ईकारः तयोः गुणः एधेय आतां मेलयामः एधेयाताम् इति रूपं सिद्धं भवति एधेत एधेयाताम् सम्यक् ततः झस्य इदानीं बहुवचनस्य यत्र रूपं साधनीयं वर्तते तदर्थं सूत्रम् अत्र पठ्यमानं वर्तते यतोहि विशिष्टं विधानं तत्र किञ्चन अपेक्षितं सूत्रं वर्तते झस्यरन् इति झस्य इति षष्ठीविभक्तेः एकवचनान्तं रूपं भवति सम्यक् रन् इति च प्रथमाविभक्तेः एकवचनान्तं भवति सम्यक् तत्र किं किं प्रकृतसूत्रं प्रति अनुवर्तते इति पश्यामः तार्तीकम् इदं सूत्रं भवति अर्थात् तृतीयाध्यायस्थं सूत्रं चतुर्थः पादः पञ्चोत्तरशततमं च इदं सूत्रं भवति अस्तु कथयति लिङः सीयुट् इत्यतः लिङः इत्यनुवर्तते यतोहि समीपे एव तत् सूत्रं वर्तते अधुनैव अस्माभिः पठितं तावदेव समस्तपदं यत्किमपि सूत्रे नास्ति तदाह नाम अतः सूत्रस्य अर्थं कथयति किं लिङो झस्येति तत्र लिङः स्थाने यः झ विहितः भवति मूलसूत्रार्थं पश्यामः लिङो झस्य रन् स्यात् इति नाम लिङ् इति प्रत्ययस्य स्थाने यः झ इति आदेशः कृतः भवति तस्य झ इत्यस्य स्थाने रन् इति आदेशः भवति सम्यक् व्याख्याता कथयति लिङादेशस्य लिङः झस्य नाम लिङः स्थाने यः आदेशः विहितः झ समीचीनम् अग्रे कथयति अनेकाल्त्वात् सर्वादेशः इति नाम रन् इति अनेकाल् वर्तते अतः सर्वस्यापि झ इत्यस्य स्थाने भवति इति भावः सम्यक् ततः क्रियापदं साधनीयं वर्तते मूले प्रदत्तं वर्तते एधेरन् तत्र कथयति व्याख्याता एधेरन् इति कथयति झस्य रन् नाम एध् झ ततः एध् रन् ततः शप् एवं खलु एध् अ रन् स्यूडागमः एवं खलु एध् अ सीय रन् सलोपः एध् अ ईय रन् आदुगुणः एधेय रन् यलोपः केन लोपो वियोर्बलि एधेरन् इति रूपं तत्र सिद्धं भवति समीचीनम् इति प्रथमपुरुषः सिद्धः लिङ्लकारे आत्मनेपदे एदधातोः मध्यमपुरुषं प्रति गच्छामः मूले एधेथाः इति रूपं प्रदत्तं वर्तते व्याख्याता कथयति एधेथा इति कथयति थास् नाम एध् थास् सीयुट् एध् सीय थास् शप् एध् एध्
असीयथास् सीयुटस्य लोपः नाम लिङ्गस्य लोपोऽनन्त्यस्य इत्यनेन एध एध अ ईय थास् आदुगुणः एधेय थास् यलोपः लोपो विरोलि एधे थास् थासस्य ऋत्वविसर्गौ न थास् इत्यस्य यः सकारः तस्य ऋत्वं तस्य च विसर्गः एधे थाः इति रूपं सिद्धं भवति मध्यमपुरुषस्य एकवचने। द्विवचने कथयति एधेयाथान् यथा आतामि परतः साधितं खलु रूपं तद्वत् अत्रापि अस्ति प्रत्ययगतवर्णभेदः तावदेव नाम तत्र तकारः वर्तते अत्र थकारः अस्तु आथाम् एध आथाम् सीयुट् लिङ्गः सीयुट् एध सीय आथाम् सलोपः एध ई आथाम् एध ईय आथाम् शप् एध अ ईय आथाम् आदुगुणः एधेय आथाम् सम्यक् निमित्तं नास्ति परतः अतः लोपो वियोर्वलि इत्यपि न भवति एधेयाथाम् प्रक्रियायां किञ्चित् भेदः दृश्यते पूर्वं शपमादौ कृतवान् पश्चात् सीयुटं प्रकृते सीयुटमादौ कृतवान् पश्चात् सलोपं शपं च अतः सूत्रेषु कस्य आदौ प्रवृत्तिः भवति इति बुद्धौ कृत्वा वयं सूत्राणां प्रवृत्तिं प्रदर्शयितुं शक्नुमः अथवा अव्यभिचारः अस्ति तर्हि यस्य कस्यापि प्रवृत्तिः तत्र भवितुम् अर्हति यद्यपि यस्य कस्यापि प्रवृत्तिः इति न भवति सूत्रेषु तदेव पूर्वत्वं परत्वं वा वीक्ष्य अस्माभिः प्रवृत्तिः दर्शयितुं शक्या क्वचित् कामचारोऽपि भवति न बाध्यबाधकाभावे यस्य कस्यापि प्रवृत्तिः भवितुम् अर्हति इत्यपि भवति अस्तु एवञ्च द्विवचनस्यापि रूपं मध्यमपुरुषे साधितं बहुवचने क्रियापदं भवति एधेध्वम् इति तत्र एधध्वं व्याख्याता कथयति ध्वम् अर्थात् एधध्वं सीयुट् एध सीय ध्वं शप् एध अ सीय ध्वं सलोपः एध अ ईय ध्वं नाम लिङ्गस्सलोपोऽनन्त्यस्य इत्यनेन आदुगुणः एधेय ध्वं सम्यक् यलोपः लोपो वियोर्वलि एधेध्वं मेलनेन एधेध्वम् इति रूपं सिद्धं भवति सम्यक् इति मध्यमपुरुषोऽपि सिद्धः अधुना उत्तमपुरुषस्य रूपाणि अस्माभिः ज्ञातव्यानि वर्तन्ते तदर्थं तत्र सूत्रम् अग्रे पठनीयं वर्तते सम्यक् सूत्रं च वर्तते एवम् इटोत् सम्यक् सूत्रे द्वे पदे स्तः इटः इति एकं षष्ठ्यन्तं पदं भवति अत् इति च प्रथमान्तं भवति विधीयमानं प्रथमान्तम् अस्ति सम्यक् तदेव व्याख्यातापि पदच्छेदं कथयन् अस्ति इटः अत् इति छेदः नाम एवं रीत्या सूत्रस्य पदच्छेदः कर्तव्यः इति भावः ततः किं किम् अत्र अनुवर्तते इति कथयति लिङ्गस्सीयुट् इत्यतः लिङ्गः इत्यनुवर्तते नाम अस्मात् सूत्रात् लिङ्गः इत्यस्य अनुवृत्तिः भवति सम्यक्
तदाह लिङ्गादेशस्येति व्याख्यायां लिङ्गादशस्य इति जातं वर्तते। तत्र एकारः स्थापनीयः तकारात् परतः। यदि सः टङ्कणदोषः भवतामपि अस्ति तर्हि समीकुर्वन्तु, अन्यथा क्लेशो नास्ति। सूत्रार्थमुच्यते, मूले पश्यामः। लिङ्गादेशस्य इटः अत् स्यात् इति। एवं खलु। इट् इति यः लादेशः वर्तते सः लिङ् इति प्रत्ययस्य स्थाने अपि विधीयते। अतः तस्य इटः स्थाने अत् इति आदेशो भवति इति भावः। व्याख्याता कथयति अच्छघेः इत्यत्र इव आदेशे तकारः उच्चारणार्थः एव इति। अत् इत्यत्र यः आदेशः कृतः खलु तत्र तकारः केवलः उच्चारणार्थः एव वर्तते। कथयति न तु इतसंज्ञकः इति शब्देन्दुशेखरे दिव अवूत् इत्यत्र प्रपञ्चितम्। अयम् इतसंज्ञकः नास्ति, अयं तित् नास्ति, अयम् आदेशः तित् नास्ति। त इतयस्य सः तित् नास्ति। कुतः? निश्चयेन तत्र तित् स्वरितम् इत्यादयः स्वराः तितः आश्रित्य विहिताः ये वर्तन्ते, अथवा तितम् आश्रित्य ये विहिताः वर्तन्ते, ते नात्र अपेक्षिताः स्युः इति शब्देन्दुशेखरे श्रीमता नागेशभट्टेन प्रतिपादितं वर्तते। अग्रे इतसंज्ञकः एव इति अन्ये केचन विद्वांसः अयम् आदेशः यः वर्तते अत् तत्र विद्यमानः तकारः इतसंज्ञकः इति केचन कथयन्ति। एवं खलु। कथयति न विभक्तौ तु स्माः इति निषेधस्तु न। एवं खलु। यतोहि विभक्तिस्थाः तवर्गसकारमकाराः इतसंज्ञकाः न भवन्ति। इतसंज्ञायाः निषेधः अत्र प्रवर्तते इति तु न केषां मते ये इतसंज्ञकः एव इति कथयन्ति। कुतः कथयति आदेशत्वात् प्राक् विभक्तित्वाभावात्। एवं खलु। आदेशत्वं यावता न स्यात् ततः पूर्वम् अस्य विभक्तित्वम् एव नास्ति। यतोहि आदेशानन्तरमेव तत्र इट् इति प्रत्यये विभक्तिधर्मः यः वर्तते सः अस्मिन् प्रवेक्ष्यति। तस्य प्रवेशानन्तरमेव न विभक्तौ तु स्माः इत्यस्य प्रवृत्तिः भवति। अतः न विभक्तौ तु स्मः इत्यस्य न प्रवृत्तिः नास्ति। अतः ततः प्रागेव प्रकृते तत्र हलन्त्यम् इत्यनेन इतसंज्ञा उच्यते। हलन्त्यम् इत्यस्य कृते तु विभक्तित्वम् अपेक्षितम् इति नास्ति। अतः तस्य निषेधः यः वर्तते न विभक्तौ तु स्मः तस्मै विभक्तित्वम् अपेक्षितं, तच्च अत्र न प्रवर्तते इति भावः। एवं खलु। कथयति झस्यरन् इत्यत्र तु लक्ष्यानुरोधेन झस्यरन् इति सूत्रं पठितं खलु अधुनैव। लक्ष्यानुरोधेन संयोगान्तलोपमाश्रित्य नकारान्तप्रश्लेषात् उपदेशे अन्त्यत्वाभावान् नकारस्य न इतसंज्ञा इत्यलं न। तर्हि झस्यरन् इत्यत्र इतसंज्ञा कुतो न क्रियते? उपदेशः खलु, अन्त्यः च नकारः इतसंज्ञकः वर्तते। इचेत् तथा न। कुतः? प्रथमं कारणं तु लक्ष्ये तस्य नकारस्य श्रवणम् अपेक्षितं। लक्ष्यं च किं? लक्ष्यं तत्र एधेरन् इत्यादि। तर्हि युक्तिः का? कथं वार्यते इति चेत् तदेव संयोगान्तलोपमाश्रित्य नकारान्तप्रश्लेषात्
नाम अत्र वस्तुतः रन् इति प्रत्ययः नास्ति। प्रत्ययस्य तत्र ग्राह्यं स्वरूपमिदं वर्तते। वस्तुतः अनुबन्धसहितः प्रत्ययः तु अयं झस्य रन् न, नाम प्रत्ययादेशः, रन् इति आदेशः वस्तुतः रन् न इति वर्तते। तत्र नकारद्वयमस्ति इति भावः। द्वितीयस्य नकारस्य संयोगान्तस्य लोपः इत्यनेन लोपः क्रियते। एवं खलु। नाम प्रत्यये अस्मिन् यः नकारः साक्षात् श्रूयमाणः वर्तते रन् इत्यत्र, सः न अन्त्यः। एवं खलु। हलन्त्यम् इति तु अन्त्यस्य एव अलः लोपं कर्तुं प्रभवति। प्रकृते अन्त्यः नास्ति अयं रन्, रन् इत्यत्र विद्यमानः नकारः। अत्र इतोपि एकः नकारः अस्ति। तर्हि इतोपि अस्ति, यदि सः कुतो न श्रूयते। कुतो न श्रूयते नाम संयोगान्तस्य लोपः इत्यनेन लोपः भवति। तदेव व्याख्यात्र उक्तं, लक्ष्यानुरोधेन संयोगान्तलोपमाश्रित्य नकारान्तरप्रश्लेषात्, नाम अत्र अन्यः अपि नकारः वर्तते, उपदेशे अन्त्यत्वाभावात्, नाम उपदेशे अस्य दृश्यमानस्य नकारस्य अन्त्यत्वं न भवति इति कृत्वा नकारस्य नेत्संज्ञा इत्यलम्। उपदेशे साक्षात् यः नकारः दृश्यमानः वर्तते तस्य इतिसंज्ञा न भवति इति पर्याप्तम् एतेन विवरणेन इत्युच्यते। सम्यक्। एतादृश्यः युक्तयः पूर्वमपि अस्माभिः आश्रिताः वर्तन्ते, इतः परमपि आश्रयिष्यन्ते। सम्यक्। अस्तु। तर्हि इडोत् इत्यत्रापि यः तकारः वर्तते तत्र मतभेदः वर्तते। सः उच्चारणार्थः एव, इतिसंज्ञकः न। अपरेषां मते इतिसंज्ञकः अस्ति। उभयोः अपि मते कथञ्चिदपि तकारः न तिष्ठति, नाम अ एव गृह्यते। अत्र मतभेदस्तु कदाचित् स्वरप्रवृत्तिमादाय जातः स्यात्। उद्ग्रन्थाः तदर्थं द्रष्टव्याः। शब्देन्दुशेखरादिषु तत्र प्रपञ्चितं वर्तते इत्युक्तमेव। शेखरस्थः सः विषयः इति कृत्वा सद्यः अस्माभिरपि न चर्च्यते। अस्तु। कथयति, एधेया इति व्याख्याता। मूले रूपं प्रदत्तं वर्तते खलु, एधेया इति। तत्र कथयति, इट् इति अकारादेशः, नाम इट् तस्य अकारादेशः, नाम एध् इट्, इटः इ अवशिष्यते, एध् अ। कथयति सीयुट्, एध सीय अ शप्, एध अ इटोत् इति विहितः खलु। एध अ सीय अ, सलोपः। एवं खलु। नाम तत्र लिङ्गस्सलोपोऽनन्त्यस्य इत्यनेन सीयुटः सकारस्य लोपः। एध् इ ईय अ आदुगुणः। एधेय आ मेलयामः यदि, एधेया इति रूपं सिद्धं भवति। सम्यक्। अग्रे द्विवचने एधेवहि इति रूपं वर्तते, बहुवचने च एधेमहि इति च रूपं वर्तते। व्याख्याता कथयति, वहिमह्योः सीयुट्। एवं किल। तत्र एधवहि एधमहि एधसीयवहि एधसीयमहि इति स्थितिः। सलोपः एध ईय वहि एध ईय महि, शप् एध अ ईय वहि एध अ ईय महि आदुगुणः। एधेय वहि एधेय महि यलोपः,
लोपो विरोधि इत्यनेन एधेव हि एधेमहि इति रूपद्वयम् इदमपि सिद्धं भवति। सम्यक् इति व्याख्याता अग्रे कथयति इति विधिलिङ् प्रक्रिया नाम विधिलिङ् लकारसम्बद्धा एषा प्रक्रिया अत्र सिद्धा भवति इति भावः। सम्यक् ततः अग्रे कथयति नाम इदानीम् आशीर्लिङ्लकारं प्रति गच्छन् अस्ति व्याख्याता। विधिलिङ्लकारस्य रूपाणि तु एधधातोः सम्पन्नानि। व्याख्याता मूले उक्तं विषयम् इङ्गितं करोति, विषयं प्रति इङ्गितं करोति आर्धधातुकत्वात् इति। मूले उक्तं खलु, परन्तु मूले आर्धधातुकत्वात् यस्यां पङ्क्तौ आगतं सा पङ्क्तिः एवमस्ति मूले, अवलोक्यताम्। आशीर्लिङि आर्धधातुकत्वात् लिङः सलोपो न इत्यस्ति। एवं किल, नाम लिङाशिषि इत्यनेन इति भावः। नाम आशिषि यः लिङ् तस्य आर्धधातुकसंज्ञा भवति इति खलु अस्माभिः पूर्वं दृष्टम्। एवं खलु, अतः तेन आर्धधातुकत्वं तस्य भवति लिङ्गः। तदादेशस्यापि आर्धधातुकत्वं भवत्येव स्थानिपदभावेन। मूले उक्तं खलु सलोपो न, व्याख्याता कथयति सार्वधातुकग्रहणस्य लिङ्गस्सलोपोऽनन्त्यस्य इत्यत्र अनुवृत्तेरिति भावः इति। एवं खलु, तत्र लिङः सलोपोऽनन्त्यस्य इत्यत्र सार्वधातुकस्य इति अनुवर्तनम् आयाति खलु, तस्य अनुवर्तनं भवति खलु। अतः एव तत्र लिङः सलोपोऽनन्त्यस्य इत्यत्र अस्माभिः सूत्रार्थः दृष्टः खलु, सार्वधातुकलिङः अनन्त्यस्य सस्य लोपः भवति इति। तत्र एकः सकारो वा सकारद्वयं वा, या सुटः सकारो वा सुटः सकारो वा, उभयस्यापि निवृत्तिः भवति स्म। एवं खलु, अतः प्रकृते लिङः सलोपोऽनन्त्यस्य इत्यस्य प्रवृत्तिः आशीर्लिङ्लकारे विस्मर्तव्या, सा न अत्र भवति। समीचीनं कथयति सीयुट् सुटोरिति। मूले उक्तं खलु सीयुट् सुटोः प्रत्ययावयवत्वात् षत्वम्। एवं खलु, नाम प्रकृते सीयुट् इति प्रत्ययस्य अवयवः वर्तते। एवं खलु, यतोहि लिङः अयं विधीयते, लिङ् च प्रत्ययः वर्तते, अतः प्रत्ययत्वं सीयुटि अपि प्रविशति। प्रत्ययावयवत्वञ्च तत्र विद्यमानस्य सकारस्य लभ्यते। सुटुतिथोः इत्यनेन यः सुट् विधीयते तस्यापि प्रत्ययावयवत्वं भवति, अतः तस्य सकारस्यापि प्रकृते आदेशप्रत्यययोः इत्यनेन सूत्रेण षत्वं भविष्यति। तच्च रूपसिद्धिवेलायाम् अनुपदमेव स्फुटीकरिष्यते। तत्र कथयति लक्ष्यभेदात् पुनः प्रवृत्तिरिति भावः। नाम लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति तु नात्र शङ्कनीयम् इति कथयितुमिच्छति। एवं खलु, लक्ष्यभेदः अत्र वर्तते। सीयुटः सकारः भिन्नः, सुटः सकारः भिन्नः। एवं खलु, यदि सीयुटः एव सकारस्य पुनः
प्रवृत्तेः प्रसङ्गः अभविष्यत् तदा लक्ष्ये लक्षणं सकृदैव प्रवर्तते इति कृत्वा पुनः षत्वप्रवृत्तिः वारयितुं शक्यते स्म एतस्य न्यायस्य प्रकृते उपस्थित्या। परन्तु लक्ष्यभेदः अस्ति यदि तर्हि लक्ष्ये लक्षणं सकृदैव प्रवर्तते इत्यपि प्रकृते न प्रवर्तते इति भावः। अयञ्च विषयः अस्माभिः असकृत्श्रुतः वर्तते शब्दाधिकारादितः आरभ्य। अस्तु, अग्रे कथयति युगपदेव उभयोः षत्वम् इति अन्येन प्रकृते युगपदेव उभयोः षत्वं भवति इति अन्ये केचन प्रतिपादयन्ति। व्याख्यात्रा तु उक्तम् एकस्मिन् समये एकस्य ततः अनन्तरम् अपरस्य चापि अत्र षत्वं वक्तुं शक्यते पर्यायेण। अपरे केचन कथयन्ति नाम अत्र षत्वं युगपदेव प्रवर्तनीयम् इति। सम्यक्। अग्रे तत्र उदाह्रियते अधुना, नाम सैद्धान्तिकान् विषयान् अत्र अपेक्षितान् सर्वान् उक्त्वा ततः उदाहरणं प्रस्तौति। मूले उदाहृतं किल एधिशीष्ट, तदुदाह्रियते। व्याख्याता तत्र कथयति एधिशीष्टेति कथयति आशिषिलिङ्गः तादेशः एवं खलु। आशिषिलिङ् लोटौ इति आशीर्वादार्थे अत्र लिङ्, एध् लिङ्, लिङ्गः स्थाने त इति आदेशः एध् ता कथयति आर्धधातुकत्वान् न शप्, यतोहि कर्तृर्थे सार्वधातुके इत्युच्यते खलु। प्रकृते तु लिङ्गाशिषि इत्यनेन आर्धधातुकत्वं विहितं वर्तते, अतः आर्धधातुकत्वात् प्रकृते शप् न भवति इति। सम्यक्। आर्धधातुकलकारेषु अथवा आर्धधातुके परतः शप् न भवति, सार्वधातुकलकारेष्वेव अथवा सार्वधातुके परतः एव धातोः शप् भवति इति अस्माभिः पूर्वं स्फुटीकृतमेव वर्तते। किञ्च भूधातुपठनसन्दर्भे वयं स्फुटं ज्ञातवन्तः कः कः लकारः आर्धधातुकलकारः अथवा कः कः प्रत्ययः तत्र आर्धधातुकसंज्ञकः भवति, कश्च सार्वधातुकसंज्ञकः भवति इति। सम्यक्। कथयति आर्धधातुकत्वात् न शप् सीयुट्, त इत्यस्य सीयुडागमः। का स्थितिः? तत्र एध् सीय त, सम्यक्। तकारस्य सुट्, केन सुट् तिथोः का स्थितिः? एध् सीय स् ता, कथयति सीयुटः सकारात् प्रागिडागमः, नाम सीयुटः यः सकारः वर्तते तस्य ईडागमः भवति। सलोपस्तु अत्र नास्ति, कुतः? आर्धधातुकत्वात्। आन्तरिका स्थितिः एध् इ सीय स ता, यलोपः, सी इत्यस्य यकारस्य लोपः, एध् इ सी स् ता। कथयति सीयुटः सुटश्च सकारस्य षत्वं, केन? आदेशप्रत्यययोः, यतोहि सर्वाणि निमित्तानि अत्र वर्तन्ते, अतः। तर्हि का स्थितिः जायते? एध् इ शी ष ता, सम्यक्। अग्रे कथयति तकारस्य ष्टुत्वेन टकारः, तकारः यः वर्तते तस्य स्थाने टकारः आगच्छति। एध् इ शी ष ट मेलनेन एधिशीष्ट इति रूपं सिद्धं भवति। सम्यक्। तर्हि सुटः श्रवणम् अत्र स्फुटतया भवति इति न, तत्रापि आशीर्लिङ्गे स्फुटतया श्रवणं भवति इति यदुक्तं तस्य अनुभवं भवन्तः अत्र कुर्वन्तः स्युरेव। सम्यक्। अद्यतनपाठे एतावानेव विशेषः। अन्यानि च अत्र यानि क्रियापदानि वर्तन्ते तानि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्य तावत् अत्रैव मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं
तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र भुवादिप्रकरणस्यास्य अस्माकं क्रमे 45 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।